हरे कृष्ण। श्रीमद् भगवद गीता पंचम अध्याय अथ कर्म संन्यास योग। अर्जुन उवाच सन्न्यासं कर्मणं कृष्ण पुनः योगं च संशसि यश्रेय एतय एकं तत् मे ब्रूहि सुनिश्चितं। श्रीभगवानुवाच सन्न्यासः कर्मयोगः निःश्रेयसकरौ उभौ तया तु कर्म सन्न्यासात् कर्मयोग विशिष्यते। ज्ञेयः स नित्यः सन्न्यासी येन दृष्टि न काङ्क्षति निर्द्वन्द्वः हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकम् अपि अस्थितः सम्यक् उभौ विन्दते फलम्। यत्साङ्ख्यः प्राप्यते स्थानं तत् यज्ञै अपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासो तु महाबाहो दुःखम् आप्तुम् अयोगतः योगयुक्तः मुनिर्ब्रह्म न चिरेण अधिगच्छति योगयुक्तः विशुद्धात्मा विजित्वा जितेन्द्रियः सर्वभूतात्मा भूता कुर्वन्नपि न लिम्पते न एव कञ्चित् करोमि इति युक्तमन्यत तत्त्ववित् पश्वन् श्रीवन् सपृशन् जिघ्रन् अस्मन् गच्छन् स्वपना प्रलपन् विसृजन् गहनन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियर्थेषु वर्तन्ते इति धारयन्। ब्रह्मणि आदाय कर्मणि संज्ञं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रम् इव अम्बसा कायेन मनसा बुद्धा कैवल्य इन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा आत्मशुद्धये युक्तः कर्म फलं त्यक्त्वा शान्तिम् आप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तः निबध्यते सर्वकर्माणि मनसा सन्न्यस्य आस्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कीर्तिं न कर्माणि लोकस्य सृजति प्रभुः कर्मफलसंयोगं स्वभावतो प्रवर्तते न अद्यते कस्यचित् पापम् न च एव सुकृतिं विभुः अज्ञानेन वृत्तिं ज्ञानम् तेन मुह्यन्ति जन्तवः ज्ञानेन तु तत् अज्ञानम् येषां नाशितमात्मनः तेषामदित्यवहत् ज्ञानम् प्रकाशयति तत्परम् तद्बुद्ध्वा तदात्मा तन्निष्ठः तत्परायणः गच्छन्ति अपुराणवृत्तिम् ज्ञाननिर्धूतकल्मषः विद्याविनयसम्पन्ने ब्रह्मणे गभीहस्तिनि सुनीचैव स्वपाके च पण्डिताः समदर्शिनः इह एव तेजितः सर्ग येषां सम्यक्स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थितः न प्रहुष्यति प्रियम् पाप्या न उद्विजेत पाप च अप्रियम् स्थिरबुद्धिः सङ्मूढः
ब्रह्मविद् ब्रह्मणि स्थितः व्याः स्वपर्शेषु असक्तात्मा विन्दति आत्मनि यत् सुखम् सब्रह्मयोगयुक्तात्मा सुखम् अक्षयमश्नुते ये हि संस्पर्शाजा भोगदुःखयो न एव ते आदि अन्तवन्तः कान्तेय न तेषु रमते बुधः श्लोकतिय एव सह षडुम् प्राक्शरीरविमोक्षणात् कामक्रोध उद्भवं वेगम् स युक्तः स सुखी नरः यान्तसुखान्तरारम् तथा अन्तर्जति एव यः स योगी ब्रह्मनिर्वाणम् ब्रह्मेभूतधिगच्छति लभन्ते ब्रह्मनिर्वाणम् ऋषयः स्थिना कल्मषः छिन्नद्वैधायतात्मानः सर्वभूतहिते रतः कामक्रोधाभिमुक्तानं यतीनां यतः चेतसम् हवितब्रह्मनिर्वाणं वर्तन्ते विदिता आत्मनम् स्पर्शान कृत्वा बहिर्बाह्यान् चक्षु च एव अन्तरे भ्रुवः प्राणापानो समो कृत्वा नश्यभ्यन्तरचारिणौ यत इन्द्रियमनोबुद्धि मुनिमोक्षपरायणः विगत इच्छाभयक्रोध यः सदा मुक्त एव च भोक्तारं यगतपशं सर्वलोकमहेश्वरम् सुहृदं सर्वभूतानं यद्भावं शान्तिरिच्छति इति श्रीमद्भगवद्गीता पंचम संन्यास नामक पंचम अध्याय श्लोक पठन समाप्तम। हरे कृष्ण।